वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमः सर्वेभ्यः। तर्हि अस्माभिः आदेशप्रत्यययोः इति सूत्रं पठ्यते। कः अर्थः निष्पन्नः? ऋणुकुभ्यां परस्य अपदान्तस्य आदेशरूपस्य प्रत्ययावयवस्य च सस्य स्थाने मूर्धन्यादेशः भवति इति अर्थः निष्पन्नः। अत्र रामे सु इति अवस्थायाम् अत्र इण् एकारः अस्ति, तस्मात् परः प्रत्ययस्य अवयवः अपदान्तः सकारः विद्यते। अतः तस्य स्थाने प्रकृतसूत्रेण मूर्धन्यस्य प्राप्तिः अस्ति। नापेक्षितम्। अपेक्षा अस्ति वा? अस्ति। येषाम् अपेक्षा अस्ति ते चालयन्तु, मम कोऽपि क्लेशः नास्ति। तर्हि मूर्धन्याः के? तर्हि ऋतु रसाणाम् अत्र एतेषां समेषां प्राप्तिः अस्ति, किन्तु सर्वे तु न भविष्यन्ति। तर्हि का भवेत्? तर्हि स्थानेन्तरतमा इति परिभाषया यः अन्तरतमः अस्ति स एव भविष्यति। अत्र स्थानकृतेन सादृश्येन तु कार्यं न भविष्यति। यतोहि रामे सु इत्यत्र यः सकारः अस्ति तस्य उच्चारणस्थानं दन्ताः। मूर्धन्येषु कस्यापि दन्ताः उच्चारणस्थानं नास्ति। आभ्यंतर प्रयत्नेन साम्यं यदि विचारयामः तर्हि तत्र उक्तमस्ति विवृतं स्वराणाम् ऊष्मणां च। तर्हि समेषां स्वराणां विवृतम् आभ्यंतर प्रयत्नः अस्ति, पुनः ऊष्मणाम् इत्युक्ते त्रयाणां सकाराणां हकारस्य च। तर्हि विवृतेन प्रयत्नेन दन्त्यसकारेण साकं मूर्धन्यस्य ऋकारस्यापि साम्यम् अस्ति, पुनः शकारस्यापि साम्यम् अस्ति। तर्हि आभ्यंतर प्रयत्नेनैव यदि साम्यं स्वीकुर्मः तर्हि दन्त्यस्य सकारस्य स्थाने ऋकारोऽपि प्रसक्तः भवति। अतः केवलं यदि बाह्य प्रयत्नेन साम्यं स्वीकुर्मः तर्हि दन्त्यस्य बाह्य प्रयत्नाः के? तर्हि तत्र लिखितमस्ति खरो विवाराः श्वासाः अघोषाश्च। खर मध्ये दन्त्यः सकारः अस्ति, तस्य विवारः श्वासः अघोषः अस्ति। मूर्धन्येषु ककारस्य हकारस्य च पुनः मूर्धन्यस्य सकारस्यापि कः अस्ति? विवारः श्वासः अघोषः। अतः बाह्य प्रयत्नेनैव यदि साम्यं स्वीक्रियते चेत्
टकारोऽपि प्रसक्तः, ठकारः अपि प्रसक्तः, शकारः अपि प्रसक्तः। अतः उभाभ्यां प्रयत्नाभ्याम् अत्र साम्यं स्वीकृतम्। अतः तत्र मूले लिखितमस्ति बिभ्रताघोषस्य सस्य तादृशः एव शः। बिभ्रतत्वरूप आभ्यंतर प्रयत्नवतः, अघोषत्वरूप बाह्य प्रयत्नवतः दन्त्यस्य सकारस्य स्थाने तादृशः विव्रतत्वरूप आभ्यंतर प्रयत्नवान अघोषत्वरूप बाह्य प्रयत्नवान यः मूर्धन्यः शकारः अस्ति स एव भवति। कुतः अन्येषां मूर्धन्यानां ऋकारं विहाय टा ठा डा ढा ण एतेषाम् आभ्यंतर प्रयत्नः विव्रतं नास्ति। एतेषां किम् अस्ति? स्पृष्टं। तत्र स्पृष्टं प्रयत्नं स्पर्शामः। तर्हि टा ठा डा ढा ण एतेषां किं नास्ति? विव्रतं। पुनः ऋकारस्य तु विव्रतम् अस्ति, किन्तु ऋकारस्य अघोषः नास्ति। ऋकारस्य कः अस्ति? उदात्तः, अनुदात्तः, स्वरितश्च। स्वराणाम् एते एव बाह्य प्रयत्नाः सन्ति न। तस्मात् दन्त्यस्य सकारस्य आभ्यंतर प्रयत्नः अस्ति विव्रतं, बाह्य प्रयत्नः अस्ति अघोषः। अघोषः इत्युक्ते विवारः, श्वासः अघोषः। तादृशः मूर्धन्यः वर्णः कः अस्ति? तर्हि मूर्धन्यः शकारः एव अस्ति, अन्यः कोऽपि वर्णः। तस्मात् विव्रताघोषस्य दन्त्यस्य सकारस्य स्थाने तादृशः विव्रताघोषः मूर्धन्यः शकारः एव आदेशः भवति। तदेव अत्र लिखनीयम्। विव्रताघोषस्य इति यत्तु वदन्ति सकारस्य सोष्मणः अघोषस्य अन्तरतमः स एष मूर्धन्यः इति। एते शल ऊष्माणः इति अस्ति न। अतः अन्यत्र कस्मिंश्चित् व्याख्या ग्रन्थे किं लिखितं? सोष्मणः सकारस्य अघोषस्य अन्तरतमः सः। विव्रतस्य इति न लिखितं। किं लिखितं? सोष्मणः अघोषस्य दन्त्यस्य सकारस्य स्थाने अन्तरतमः सः। तर्हि इदं तु उचितं नास्ति। कुतः? यद्यपि अस्माभिः इदं पठितं यत् शल ऊष्माणः इति, किन्तु अन्ये अपि वर्णाः ऊष्माणः सन्ति। के? तर्हि तत्र एकं प्रातिशाख्यवचनम् अत्र अस्ति। वर्गे वर्गे च प्रथमौ अघोषौ युग्मौ सोष्माणौ अनुनासिको अन्त्यः। वर्गे वर्गे च प्रथमौ। प्रथमौ इत्यस्य अर्थः कः? प्रथमः वर्णः द्वितीयः। तस्मात् प्रत्येकं वर्गे यौ प्रथमौ वर्णौ स्तः। प्रथमौ वर्णौ स्तः इत्युक्ते प्रत्येकं वर्गस्य यः प्रथमः अस्ति अथ च द्वितीयः अस्ति, तौ अपि ऊष्माणौ। तौ अपि। तर्हि यथा शलः ऊष्माणः सन्ति तथैव प्रत्येकं वर्गस्य प्रथमाः द्वितीयाश्च ऊष्माणः भवन्ति।
पुनः ते अघोषाः अपि सन्ति न वा? अतः ऊष्मणः दन्त्यस्य सकारस्य स्थाने अघोषाः ये सन्ति ऊष्माणः ते भवन्ति इति उच्यते चेत् ठकारस्यापि प्रसक्तिः अस्ति, टकारस्यापि प्रसक्तिः अस्ति। अवगतम्? सिद्धान्तकौमुद्यां किं लिखितं? बिभ्रताघोषस्य सस्य तादृशः एव सः। किन्तु अन्यत्र व्याख्यायां किं लिखितं? सकारस्य सोष्मणः, सकारस्य सोष्मणः अघोषस्य अन्तरतमः शः। अन्वयः एवमस्ति, सोष्मणः अघोषस्य सकारस्य अन्तरतमः शः अस्ति। इत्युक्ते दन्त्यः सकारः ऊष्मसंज्ञकः वर्णः अस्ति, मूर्धन्यः सकारः अपि ऊष्मसंज्ञकः वर्णः अस्ति। पुनः दन्त्यः सकारः अघोषः अस्ति, मूर्धन्यः सकारः अपि अघोषः अस्ति। अतः सोष्मणः अघोषस्य दन्त्यस्य सकारस्य स्थाने अंतरतमः मूर्धन्यः सकारः भविष्यति। यतोहि मूर्धन्यः सकारः अपि ऊष्मसंज्ञकः अस्ति, पुनः अघोषः अस्ति। किन्तु इदं यद् उक्तं तद् न्यूनम् अस्ति। अघोषेनैव यदि साम्यं स्वीकुर्मश्चेत् अघोषाः इत्युक्ते अघोषः मूर्धन्येषु टकारः अपि अस्ति, ठकारः अपि अस्ति। ऊष्मत्वम् अपि भवेत्, तर्हि ऊष्मत्वं यथा मूर्धन्ये शकारे अस्ति तथैव टकारे अपि अस्ति, ठकारे अपि अस्ति। किं प्रमाणम्? अस्माभिः तु इदमेव पठितमस्ति, सल ऊष्माणः। टकारः अपि ऊष्मसंज्ञकः अस्ति, ठकारः अपि अस्ति इति तु पठितं वा? लघुकौमुद्याम् इदम् उक्तं नास्ति, सिद्धान्तकौमुद्याम् इदम् उक्तं नास्ति। तर्हि वयं तु इदमेव जानीमः, शल ऊष्माणः। अतः दन्त्यः सकारः ऊष्मसंज्ञकः अस्ति, अतः तस्य अन्तरतमः ऊष्मसंज्ञकः मूर्धन्यः सकारः एव भविष्यति। तस्मात् सोष्मणः सकारस्य स्थाने अघोषः सोष्मणः मूर्धन्यः सकारः भविष्यति। विव्रतस्य उल्लेखस्य आवश्यकता नास्ति तर्हि इति न वक्तव्यम्। कुतः? प्रातिशाख्ये प्रत्येकं वर्गस्य प्रथमाः अपि सोष्माणः भवन्ति, द्वितीयाः अपि सोष्माणः भवन्ति इति। तत्र प्रातिशाख्यस्य वचनं दत्तं, वर्गे वर्गे च प्रथमौ अघोषौ युग्मौ सोष्माणौ। तस्मात् प्रथमौ अपि सोष्माणौ स्तः। प्रथमौ इत्यनेन प्रथमाः द्वितीयाश्च। ततश्च यथा दन्त्यः सकारः ऊष्मसंज्ञकः अस्ति तथैव ठकारोऽपि ऊष्मसंज्ञकः अस्ति। दन्त्यः सकारः यथा अघोषः अस्ति तथैव ठकारोऽपि। तर्हि अनया रीत्या उच्यते चेत् ठकारस्यापि प्रसक्तिः अस्ति। अतः इदं यदुक्तं तद् न्यूनमस्ति, येन अतिव्याप्तिः भवति। तस्मात् तदेव वक्तव्यं। विव्रताघोषस्य सस्य तादृशः एव मूर्धन्यः भविष्यति। तादृशः मूर्धन्यः कः अस्ति? मूर्धन्यः शकारः। पातुं शक्यते? तथा च प्रातिशाख्यम् अघोषस्य अन्तरतमः स एव मूर्धन्यः इति तन्न्यूनं ठकारे अतिप्रसङ्गात्। तथा च प्रातिशाख्यं वर्गे वर्गे च प्रथमौ अघोषौ युग्मौ
सोष्माणौ अनुनासिको अन्त्यः इति। अधुना तस्मात् एवं मूर्धन्यः सकारः संजातः रामेषु इति प्रयोगः स्यात्। अत्र कश्चित् प्रश्नः। एकं सूत्रमस्ति सात् पदाद्योः। सात् तेन मूर्धन्यस्य निषेधः क्रियते। सातेः सकारस्य पदादेः सकारस्य च मूर्धन्यः न भवति। सातेः सकारस्य मूर्धन्यः न भवति। तत्र अग्निसात् भवति इत्यादीनि उदाहरणानि सन्ति। अधुना पदादेः इत्यस्य उदाहरणं दधिसेचौ दधिसेचः। दधिसेचौ दधिसेचः। अत्र सेच इति पदमस्ति, तस्मात् तत्र दधि सेच अत्र सिच धातुः अस्ति न, तत्र आदौ मूर्धन्यः सकारः अस्ति। धात्वादेः सहसः इत्यनेन दन्त्यः सकारः भवति। अतः दधिसेचौ दधिसेचः इत्यादौ यः सकारः अस्ति सः आदेशरूपः अस्ति। पुनः इणः परः अस्ति, अपदान्तः अपि अस्ति। एवं च आदेशप्रत्ययोः इत्यनेन षत्वं प्राप्तमस्ति। तस्य निषेधः सात्पदाद्योः इति सूत्रेण क्रियते। एवमेव अग्निसात् भवति। अधुना तत्र एकः विचारः अस्ति। दधिसेचौ दधिसेचः इत्यत्र विच् प्रत्ययः अस्ति। आतो मनिन् वनिप् वनिपश्च इति सूत्रमस्ति। तस्मात् परम् अन्येभ्योऽपि दृश्यन्ते इति सूत्रमस्ति। अतः आदन्तेभ्यः धातुभ्यः मनिन् भवति, वनिप् भवति, वनिप् भवति, चात् विच् भवति। पुनः अन्येभ्योऽपि दृश्यन्ते इत्यनेन ये आदन्ताः धातवः न सन्ति तेभ्यः सिच् विच् विधीयते। तस्मात् दधि सिञ्चति इति दधिसेट्। पुनः दधिसेचौ दधिसेचः। अत्र उपपद समासः अस्ति। दधिसेट् दधिसेचौ कः समासः अस्ति? उपपद समासः अस्ति। तत्र एका परिभाषा पठिता स्यात्। गति कारकोपपदानां कृद्भिः सह समासवचनं प्राक् समुत्पत्तेः। गति कारक पुनः उपपदानां कृद्भिः सह यः समासः भवति सः समुत्पत्तेः प्रागेव भवति। गति कारकोपपदानां कृद्भिः सह प्राक् समुत्पत्तेः। यथा व्याघ्री, कच्छपी, धनक्रीति, इयं परिभाषा किमर्थम् अङ्गीक्रियते? तर्हि धनक्रीति इति एकः शब्दः। अत्र कर्तृकरणे कृता बहुलम्। कर्तृकरणे इत्यनेन समासः क्रियते। कर्तरि करणे च या तृतीया। कर्तरि तदन्तं सुबन्तं कृदन्तेन सह समस्यते। उदाहरणमस्ति हरित्रातः नखभिन्नः। हरित्रातः इदं कर्तृतृतीयायाः उदाहरणमस्ति। नखभिन्नः इदं करणतृतीयायाः उदाहरणमस्ति।
हरित्रातः इत्यस्य लौकिकः विग्रहः भवति हरिणा त्रातः। अलौकिकः विग्रहः कः? हरि टा क्रीत। क्रीत सु इति वक्तव्यं नास्ति, क्रीत इत्येव। कुतः? कारकस्य कृदन्तेन साकं यः समासः भवति सः सुबुत्पत्तेः प्राक् भवति। सुबुत्पत्तेः इत्युक्ते कृदन्तेन साकं यः समासः भवति सः समासः सुबन्तेन साकं न भवति। एवं च समासे सति हरित्रात इति भवति, ततः परं समुदायात् विभक्ति आगच्छति, हरित्रातः इति प्रयोगः सिद्ध्यति। तर्हि अधुना भवन्तः वदन्तु, हरित्रातः इत्यत्र त्रात इति यत् अस्ति तत् पदम् अस्ति वा? हरिपदम् अस्ति, तस्मात् विभक्ति आगता आसीत्। प्रत्ययलोपे प्रत्ययलक्षणेन हरिपदम् अस्ति, विभक्ति लुप्ता अस्ति, किन्तु प्रत्ययलक्षणेन तद् विद्यते न। किन्तु त्रात इति पदं नास्ति। हरित्रातः पदम् अस्ति, हरिपदम् अस्ति, त्रात इति पदं नास्ति। यदि कश्चित् वदेत् किमर्थम् एवं स्वीक्रियते, गतिकारकोपपदानां कृद्भिः साकं यः समासः सः सुबुत्पत्तेः प्राक् कुतः अङ्गीक्रियते? तर्हि यदि एवं न स्वीकुर्मः तर्हि धनक्रीति इति प्रयोगस्य सिद्धिः न स्यात्। तस्य प्रयोगस्य सिद्धिः न स्यात्। धनक्रीति इति प्रयोगः कथं सिद्ध्यति? तर्हि धनेन क्रीता इति लौकिकः विग्रहः, धनेन अलौकिकः विग्रहः कः? तर्हि धन का क्रीत, न तु क्रीता, क्रीत इति। यतोहि सुबुत्पत्तेः प्राक् समासः क्रियते। सुबुत्पत्तिः न भवति चेत् टापः अपि उत्पत्तिः न भवति, यतोहि सम्प्रति लिङ्गनिर्धारणस्य आवश्यकता नास्ति। लिङ्गनिश्चयस्य आवश्यकता कदा भवति? सुबुत्पत्तिः यदि कर्तव्या अस्ति चेत्। एवं च समासे सति धनक्रीत इति भवति, ततः परं क्रीतात् करणपूर्वात् इति सूत्रमस्ति स्त्री प्रत्ययेषु। क्रीतात् अस्य अर्थः अस्ति करणपूर्वकः यः क्रीतान्तः अदन्तः बहुव्रीहि अस्ति, तस्मात् ङीष् भवति। तर्हि धनक्रीत अस्य पूर्वपदं करणमस्ति न वा? धनेन अत्र करणे तृतीया अस्ति, तस्मात् करणपूर्वकं पुनः क्रीतान्तम् इदं प्रातिपदिकमस्ति न वा? पुनः अदन्तम् अस्ति न वा? अतः तेन सूत्रेण ङीष् भवति, तेन धनक्रीति इति प्रयोगः सिद्धः। यदि सुबुत्पत्तेः प्राक् समासः न स्यात्, यदि अपितु सुबुत्पत्तेः परमेव समासः स्यात्, तदा धनेन क्रीता इति लौकिकः विग्रहः स्यात्। धन टा क्रीता सु इति अलौकिकः विग्रहः स्यात्। कुतः? क्रीत शब्दात् सुप्रत्ययः आगमिष्यति चेत् आदौ लिङ्गबोधक प्रत्ययः कर्तव्यः। अन्यथा अयं शब्दः पुल्लिङ्गे अस्ति, स्त्रीलिङ्गे अस्ति, क्लीबलिङ्गे वा अस्ति इति निर्णयः अस्माभिः सुबुत्पत्तेः प्रागेव अवश्यं कर्तव्यः। तस्मात् क्रीता कश्चित् पदार्थः अस्ति स्त्रीत्वविशिष्टः, तस्मात् अत्र टाप् प्रत्ययोपि कर्तव्यः, ततः परं सुप्रत्ययः कर्तव्यः। एवं च धन टा क्रीता सु इति भविष्यति। सम्प्रति समासे सति धनक्रीता इति भविष्यति। अधुना अदन्तत्वम् अस्ति वा? तर्हि क्रीतात् करणपूर्वात् इत्यस्य प्रवृत्तिः न स्यात्, यतोहि अनेन अदन्तेभ्यः एव ङीष् प्रत्ययः विद्यते। एवं च धनक्रीति तथैव व्याघ्री कच्छपि इत्यादयः
नैके शब्दाः सन्ति। एतेषां शब्दानां सिद्धिः यथा स्यात् तदर्थम् अस्माभिः इयं परिभाषा अवश्यं स्वीकर्तव्या। का परिभाषा? गति कारकोपपदानां कृद्भिः सह समासवचनं प्राक्। तर्हि दधिसेचौ दधिसेचा इत्यत्रापि दधि इति उपपदम् अस्ति, इत्युक्ते कुम्भकारः इति वत् समासः अस्ति। दधि दधि सिञ्चति इति लौकिकः विग्रहः, दधि ङस् सेच इति अलौकिकः विग्रहः। अत्र कर्तृकर्मणोः कृति इत्यनेन षष्ठी भविष्यति। ततश्च समासे सति दधि सेच इति जातं, पुनः दधि सेच दधि सेचौ दधि सेचा एवं रूपाणि भवन्ति। अधुना वदन्तु दधि सेचौ इत्यत्र सेचः सकारस्य स्थाने आदेश प्रत्ययोः इति सूत्रेण मूर्धन्यः शकारः प्राप्तः अस्ति। तस्य निषेधः अस्माभिः केन सूत्रेण क्रियते? सात् पदाद्योः। सात् पदाद्योः इत्यस्य कः अर्थः? पदादेः सकारस्य सातेः सकारस्य च न स्यात्। तर्हि अत्र दधि सेचौ अत्र सेच इति पदम् अस्ति वा? नास्ति, तस्मात् तु विभक्ति नैव आगता। दधि पदम् अस्ति, दधि सेचौ इति पदम् अस्ति, सेच इति पदं कुतः? तत्र तु सुबुत्पत्तेः प्रागेव समासः संजातः अस्ति। अतः सेच इत्यस्मात् परं कापि विभक्ति नागता या लुप्ता, पुनः तस्य प्रत्ययलक्षणं कृत्वा अत्र सुप्तिगन्तं पदम् इत्यनेन पदत्वं स्यात् इति वक्तुं रामकृष्णौ गच्छतः अत्र द्वयोः अपि पदत्वं वक्तुं शक्यते। राजपुरुषः, अत्र राजा इदमपि पदमस्ति, पुरुषः इदमपि पदमस्ति। कुतः? राजन् घस् पुरुष सु। तर्हि राजन् घस् इत्यस्य पदत्वम् अस्ति न वा? पुरुष सु इत्यस्य पदत्वम् अस्ति न वा? समासे सति सुपः लुक्, ततः परं समुदायात् विभक्ति आगता। एवं च राजपुरुषौ इदमपि पदमस्ति, राज इदमपि पदमस्ति, पुरुष इदमपि पदमस्ति। किन्तु दधि सेचौ इत्यत्र सेच इति पदं कुतः? तस्मात् विभक्ति नैव आगता, सुबुत्पत्तेः प्रागेव समासः संजातः। एवं च सेच इति पदं नास्ति, तर्हि अत्र यः सकारः सः पदादिः अस्ति वा? पदादिः नास्ति चेत् सात् पदाद्योः इत्यनेन कथं निषेधः? प्रश्नः अवगतः न वा? दधिसेचौ दधिसेचः इत्यत्र सात् पदाद्योः इत्यनेन सकारस्य या प्राप्तिः अस्ति मूर्धन्यस्य शकारस्य, तस्य निषेधः न स्यात्। कुतः? सकारस्य पदादित्वाभावात्। दधिसेचौ इत्यत्र यः सकारः अस्ति सः पदादि। कुतः? सेच इति पदं नास्ति। सेच इति पदं कुतः नास्ति? यतोहि अत्र सेच पदात् विभक्तेः उत्पत्तेः प्रागेव समासः संजातः अस्ति। ततश्च अत्र षत्वं स्यात्, मूर्धन्यः शकारः स्यात्। किन्तु मूर्धन्यः सकारः इष्टः नास्ति, तर्हि किन्तु सूत्रेण तु निषेधः न स्यात्। अतः कथं वारणं? तर्हि भाष्यकारेण अत्र एकः उपायः कृतः। सात् पदाद्योः इति सूत्रमस्ति, तत्र पदाद्योः इत्यत्र समासः कः?
पदादि साच्च पदादिश्च इति सात पदादि तयोः सात पदाद्योः इति अस्ति। किन्तु पदादिः इदं पदमपि समस्तमस्ति न। अत्र कः समासः? पदस्य आदिः पदादिः इति समासः सामान्येन दृश्यते। पदस्य यः आदिः इत्युक्ते प्रथमावयवः सकारः अस्ति तस्य स्थाने मूर्धन्यः न भवति इति सामान्येन प्रतिभाति। किन्तु भाष्यकारेण अत्र उक्तं यत् अयं समासस्त्वस्त्येव अपरः अपि समासः अत्र अस्ति। पदात् आदिः पदादिः कः समासः अस्ति? पंचमी तत्पुरुषः अस्ति। पदात् आदिः पदादिः। पंचमी तत्पुरुषः केन? पंचमी भयेन इति सूत्रमस्ति। पंचमी तर्हि पंचम्यन्तं सुबन्तं भय प्रकृतिकेन सुबन्तेन सह समस्यते व्याघ्रभयम्। अत्र पदभयम् इति अस्ति वा? अत्र तु पदादिः अस्ति। पंचम्यन्तस्य सुबन्तस्य भयेन साकं समासः भवति। आदिशब्देन साकं समासः तेन सूत्रेण न भवति। पुनः तत्रैव वार्तिकमस्ति भय भीति भीति भीरिति वक्तव्यम्। अतः भवद्भिः उच्यते पदात् आदिः पदादिः इति पंचमी तत्पुरुषः अत्र अस्ति। किन्तु पंचमी तत्पुरुषः केन सूत्रेण भविष्यति? तर्हि योग विभागं कुर्मः। पंचमी भयेन इति सूत्रस्य पंचमी इति एकः योगः, भयेन इति पंचमी इत्यस्य अर्थः भविष्यति पंचम्यन्तं सुबन्तं सुबन्तेन सह समस्यते। तर्हि पदात् इति पंचम्यन्तं सुबन्तम् अस्ति, आदिः इति अपरं सुबन्तम् अस्ति। अतः समासे सति पदादिः इति भवति। एवं च पदादिः इत्यस्य द्वौ अर्थौ। पदस्य आदिः पदादिः, पुनः पदात् आदिः पदादिः। पदस्य आदिः पदादिः इत्यस्य अर्थः पदस्य प्रथमावयवः। पदात् आदिः इत्यस्य कः अर्थः? पदात् परः यः आदिः सकारः। पदात् तस्य स्थाने अपि मूर्धन्यादेशः न भवति इति पंचमी पक्षे अर्थः। षष्ठी पक्षे कः अर्थः? पदस्य आदेः सकारस्य स्थाने मूर्धन्यादेशः न भवति। पंचमी तत्पुरुष पक्षे पदात् परस्य आदेः सकारस्य स्थाने मूर्धन्यादेशः न भवति। सः आदिः सकारः पदस्य भवेत् अपदस्य वा इत्यत्र आग्रहः अधुना नास्ति। एवं च दधि सेचौ। दधि इति तु पदमस्ति न वा? दधि इत्यस्य तु षष्ठी विभक्ति आसीत्, तस्याः लुक् अधुना प्रत्ययलोपे प्रत्ययलक्षणेन सा विभक्ति विद्यते। तस्मात् दधि इदं तु सुक्तिगन्तं पदम् इत्यनेन पदम् अस्ति। तर्हि पदं किमस्ति? दधि। तस्मात् परः सेच इत्यस्य आदिः सकारः विद्यते न वा? तस्य स्थाने मूर्धन्यादेशः न भविष्यति। एवं च दधिसेचौ दधिसेचः इत्यादौ यदा गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषया उपपदस्य सुबुत्पत्तेः प्राक् समासः स्वीक्रियते तदा सत्वं यथा न स्यात् तदर्थं भाष्यकृद्भिः सात्पदाद्योः इत्यत्र पदादि शब्दे पंचमी तत्पुरुषः स्वीकृतः अस्ति। तेन अत्र सत्वस्य
मूर्धन्यस्य निषेधः भवति। अवगतम्? इदं तात्पर्यं सर्वैः अवगतम्? अवगतं न वा? तर्हि प्रश्नः भवति, अत्र पङ्क्तिं पठामः। ननु दधिसेचः इत्यादौ प्राक् सुबुत्पत्तेः समासे षत्वं वारयितुं पदात् आदिः पदादिः इति पंचमी समासो भाष्ये उक्तः। कस्मिन् भाष्ये उक्तः अस्ति? तर्हि न लुम्ताङ्गस्य इति सूत्रमस्ति। किं सूत्रमस्ति? न लुम्ताङ्गस्य इति सूत्रं यैः पठितमस्ति, येषां पाठ्यक्रमे आगतं। तत्र उत्तरपदत्वे च पदादिविधौ इति वार्तिकमस्ति। तस्य वार्तिकस्य व्याख्यानावसरे अयमपि विचारः आगतः अस्ति। अतः कुत्र भाष्ये उक्तमस्ति? न लुम्ताङ्गस्य इति सूत्रस्य भाष्ये अयं विचारः अस्ति। अस्तु, तर्हि प्रकृते अनेन किम्? तर्हि यथा दधिसेचौ दधिसेचः इत्यादौ सात्पदाद्योः इत्यनेन मूर्धन्यस्य शकारस्य निषेधः संजातः, तथैव रामेषु इत्यत्रापि स्यात्। कथं? स्वादिस्व सर्वनामस्थाने इति सूत्रं पठितं न वा? स्वादिस्व अष्टाध्याय्यां सुप्तिगन्तं पदम् इदं सूत्रं पदसंज्ञा विधायकम् अस्ति। अनेन सुबन्तस्य तिङन्तस्य च पदसंज्ञा क्रियते। किन्तु अपरमपि सूत्रमस्ति स्वादिस्व सर्वनामस्थाने, स्वादिषु असर्वनामस्थानेषु प्रत्ययेषु परतः पूर्वं पदं भवति। इत्युक्ते अनेन प्रकृतिभागस्य पदसंज्ञा क्रियते। निष्कर्षः अस्ति हलादौ प्रत्यये परतः। तर्हि रामेषु इत्यत्र रामे इति पदमस्ति। सु इति प्रत्यये परे रामे इति यत् अस्ति तस्य स्वादिस्व सर्वनामस्थाने इति सूत्रेण पदसंज्ञा विद्यते। अधुना अस्माभिः सात्पदाद्योः इत्यस्य कः अर्थः कृतः? पदात् परः यः आदिः दन्त्यः सकारः तस्य स्थाने मूर्धन्यः शकारः न भवति। तर्हि पदं किं? रामे। तस्मात् परः आदिः, सु इति प्रत्ययस्य आदिः दन्त्यः सकारः अस्ति न वा? तर्हि तस्य स्थाने मूर्धन्यः सकारः न भविष्यति। एवं च रामेषु इत्यत्र दोषः। कथं षत्वम् इति प्रश्नः अस्ति। तदेव वदति। ननु दधिसेचः इत्यादौ प्राक् सुबुत्पत्तेः समासे षत्वं वारयितुं पदात् आदिः पदादिः इति पंचमी समासो भाष्ये उक्तः। ततश्च इहापि, इहापि इत्युक्ते रामेषु इत्यत्रापि सात्पदाद्योः इति निषेधः स्यात्। रामेषु इत्यत्रापि निषेधः स्यात्। कुतः? अत्रापि पदात् परः आदिः दन्त्यः सकारः विद्यते। एवं च कथं सत्वम् इति चेत् नैवम्। तस्मिन्नेव सूत्रे इत्युक्ते सात्पदाद्योः इत्यस्मिन् सूत्रे सातिग्रहणेन इदं ज्ञाप्यते यत् यत्र स्वादिस्व सर्वनामस्थाने इत्यनेन पदसंज्ञा भवति तस्मात् पदात् परस्य आदेः सकारस्य
सत्वस्य निषेधः न भवति। इदं सातिग्रहणेन ज्ञाप्यते। कथं पश्यन्तु, अग्निसात् भवति इदम् उदाहरणमस्ति। अत्रापि अग्नि इति पदमस्ति। अग्निसात् भवति इत्यत्र अग्नि इति सम्प्रति सात् पदाद्योः इत्यस्मिन् सूत्रे सातिग्रहणं मास्तु। तर्हि किं सूत्रं भविष्यति? पदादे, षष्ठ्येकवचनं पदादे। तस्य द्वौ अर्थौ। पदस्य आदेः सकारस्य स्थाने मूर्धन्यः सकारः न भवति। पुनः पदात् परस्य आदेः सकारस्य स्थाने मूर्धन्यः न भवति। एवं च अग्निसात् इत्यत्र पदं किमस्ति? अग्नि। तस्मात् परः आदिः सकारः सात् इत्यस्य सकारः अस्ति न वा? तस्य स्थाने आदेश प्रत्ययोः इत्यनेन मूर्धन्यः प्राप्तः अस्ति। अनेन निषेधः भविष्यति। तर्हि पदादेः इत्येव सूत्रं स्यात्। तेनैव अग्निसात् इत्यादौ अपि मूर्धन्यस्य शकारस्य निवृत्तिः भविष्यति। सूत्रे सातिग्रहणं व्यर्थम्। सूत्रे अग्नि इति पदं कथमस्ति? तर्हि तत्रापि स्वादिषु साति प्रत्ययः अपि अस्ति। अयमपि तद्धित् प्रत्ययः अस्ति। अयमपि तस्मात् अग्निसात् इत्यत्र अग्नि इत्यस्यापि स्वादिषु सर्वनामस्थाने इत्यनेन पदसंज्ञा विद्यते। एवं च सातिग्रहणं व्यर्थीभूय बोधयति। किं बोधयति? स्वादिष्व सर्वनामस्थाने इत्यनेन यस्य पदसंज्ञा विद्यते। स्वादिष्व इत्यनेन यस्य पदसंज्ञा विद्यते तस्मात् पदात् परस्य, तस्मात् यत् सत्वस्य निषेधः सात् पदाद्योः इति सूत्रेण न भवति। पंचमी समासेन यः सत्वस्य निषेधः विहितः सः निषेधः कुत्र न भवति? यत्र स्वादिष्व सर्वनाम स्थाने इत्यनेन पद संज्ञा विद्यते तथा भूतात् पदात् परस्य आदेः सकारस्य स्थाने सत्वस्य निषेधः न भवति इति सातिग्रहणेन ज्ञाप्यते। अन्यथा सातिग्रहणं व्यर्थं स्यात्। कुतः? पदादेः इत्येव यदि सूत्रं क्रियते तेनैव अग्निसात् भवति इत्यादौ अपि सत्वस्य निषेधः स्यात्। एवं च सातिग्रहणेन इदं ज्ञापितं चेत् अधुना रामेषु, अत्र रामे इत्यस्य पदसंज्ञा केन अस्ति? अनेनैव अस्ति न? अतः अत्र निषेधः न भविष्यति। पंचमी समासेन अत्र निषेधः न भविष्यति। ततश्च षत्वं भवति। दधिसेचौ दधिसेचः इत्यत्र तु भवत्येव। ठीक? तदेव वदति। स्वादिषु इति या पदसंज्ञा ताम आश्रित्य उक्त निषेधो न प्रवर्तते। उक्त निषेधः इत्युक्ते पदात् परः यः आदिः सकारः तस्य स्थाने सत्वं न भवति इति यः पंचमी समासेन अर्थः कृतः तस्मिन् पक्षे यः निषेधः भवति सः निषेधः कुत्र प्रवर्तते? यत्र सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा अस्ति। सुप्तिगन्तं तस्मात् पदात् परस्य आदेः सकारस्य तु सत्वस्य निषेधः भविष्यति। यथा दधिसेचौ दधिसेचः। दधिसेचौ इत्यत्र दधि इत्यस्य पदसंज्ञा केन अस्ति? सुप्तिगन्तं पदम् इत्यनेन अस्ति न? अतः दधिसेचौ दधिसेचः इत्यत्र तु निषेधः भविष्यति, किन्तु रामेषु इत्यत्र न भविष्यति। कुतः?
रामे इत्यस्य पद संज्ञा सुक्तिगन्तं पदम् इत्यनेन नास्ति अपितु स्वादिष्ट सर्वनामस्थाने इति सूत्रेण अस्ति। एवं च यद्यपि सात् पदाद्योः इत्यस्मिन् सूत्रे भाष्यकारेण दधिसेचौ दधिसेचा इत्यादौ सत्वस्य निषेधार्थं पंचमी तत्पुरुषः स्वीकृतः अस्ति। तस्मिन् पक्षे तस्य सूत्रस्य अर्थः कृतः पदात् परस्य आदेः सकारस्य स्थाने मूर्धन्यः न भवति इति। किन्तु अनेन निषेधेन रामेषु इत्यत्र मूर्धन्यस्य निषेधः न भवति। कुतः? सात्पदाद्योः इत्यस्मिन् सूत्रे सातिग्रहणेन इदं ज्ञाप्यते यत् यस्य स्वादिष्ट सर्वनामस्थाने इत्यनेन पदसंज्ञा भवति तादृश पदात् परस्य आदेः सकारस्य मूर्धन्यस्य निषेधः न भवति। यदि तथा स्यात् तर्हि सातिग्रहणं तस्मिन् सूत्रे व्यर्थं स्यात्। अग्निसात् इत्यादौ अग्नि इत्यस्य स्वादिष्ट सर्वनाम स्थाने इत्यनेन पदसंज्ञा अस्ति, तस्मात् परः आदिः सकारः विद्यते। तर्हि सातिग्रहणं किमर्थम्? ज्ञातं न वा? न पुनः वदतु। षष्ठी समास पक्षे स्वादिष्ट सर्वनाम स्थाने तदा तु तादृशं किमपि उदाहरणमेव नास्ति। दधिसेचौ इत्यत्र तु पदसंज्ञा कस्य अस्ति? रामेषु इत्यत्र च षष्ठी समास पक्षे प्राप्तिः नास्ति। कुतः? सु इति पदं नास्ति। षष्ठी तत्पुरुषे का अर्थः? पदस्य आदिः सकारस्य पदस्य यः आदिः सकारः तस्य स्थाने मूर्धन्यः न भवति। तर्हि रामेषु इत्यत्र सु इति पदम् अस्ति वा? अतः षष्ठी तत्पुरुषे तु समस्या एव नास्ति। किन्तु पंचमी तत्पुरुषः अवश्यं स्वीकर्तव्यः। पंचमी तत्पुरुषः, अन्यथा दधिसेचौ इत्यत्र इष्टं न स्यात्। एवं च अत्रापि शंका अस्ति, तस्याः इदं समाधानम् अस्ति। इयं पंक्ति सर्वैः अवगता? पुनः ध्यानेन पठन्तु। ननु दधिसेचौ इत्यादौ प्राक् सुबुत्पत्तेः समासे षत्वं वारयितुं पदात् आदिः पदादिः इति पंचमी समासो भाष्ये उक्तः। सुबुत्पत्तेः प्राक् समासः स्वीक्रियते तदानीम् इयं समस्या अस्ति। यदि यत्र दध्नः सेचौ षष्ठी तत्पुरुषः स्वीक्रियते इत्युक्ते तत्र अन्येभ्योऽपि दृश्यन्ते इति सूत्रे यः विच् भवति सः सोपपदात् अपि भवति, केवलात् अपि भवति। तत्र विचः उदाहरणं दत्तमस्ति रेट् रोट्। अन्येभ्योऽपि दृश्यन्ते इत्यनेन यः विच् भवति सः केवलात् धातोः अपि भवति, सोपपदात् अपि भवति। अतः सेच् सिच् धातोः विच् प्रत्यये कृते सति सेच् इति भविष्यति। सेच् सेचौ सेचः। दध्नः सेचौ इति षष्ठी तत्पुरुषः यदा क्रियते तदा तु लौकिकः विग्रहः कः? दधि गस् सिच् औ। समासे सति दधि सेच्, तस्मात् पुनः औ विभक्ति दधि सेचौ। तदा तु दधि अपि पदम् अस्ति, सेच् इदमपि पदम् अस्ति। तदा पदस्य आदिः पदादिः पदं किम् अस्ति? सेच्। तस्य आदिः सकारः अस्ति, तस्य सत्वस्य निषेधः भविष्यति। किन्तु यदि सोपपदात् विच् क्रियते
तदानीं तु सुबुत्पत्तेः प्रागेव समासः अस्ति। तदानीमपि दधि सेचौ इत्यत्र मूर्धन्यः सकारः इष्टः, तदा कथं निषेधः स्यात्? तदर्थं पंचमी समासः स्वीकृतः अस्ति। एवं च सात् पदाद्योः इत्यस्य द्वौ अर्थौ वक्तव्यौ। सातेः सकारस्य स्थाने मूर्धन्यः न भवति, इदं तु अस्त्येव। एकः अर्थः पदादेः अर्थात पदस्य आदेः सकारस्य स्थाने मूर्धन्यः न भवति। द्वितीयः अर्थः पदात् परस्य आदेः सकारस्य स्थाने मूर्धन्यः न भवति इति द्वौ अर्थौ वक्तव्यौ। तर्हि दधि सेचौ इत्यत्र उपपद समासः अस्ति, तदानीमपि मूर्धन्यस्य निषेधः भवति। षष्ठी तत्पुरुषः अस्ति, तदानीमपि मूर्धन्यस्य निषेधः अस्ति। यदा दधनः सेचौ दधि सेचौ इति अस्ति, तदा पदस्य आदेः सकारस्य स्थाने मूर्धन्यः न भवति इत्यर्थेन निषेधः वक्तव्यः। यदा उपपद समासः अस्ति उपपदमतिम् इत्यनेन, तदा पदात् परस्य आदेः सकारस्य स्थाने मूर्धन्यः न भवति इत्यर्थेन निषेधः वक्तव्यः। ततश्च रामेषु इत्यत्रापि निषेधः प्रसक्तः भवति, किन्तु अत्र निषेधः न भवति। कुतः? सात् पदाद्यो इत्यस्मिन् सूत्रे सातिग्रहणं व्यर्थीभूय इदं बोधयति यत् यस्य स्वादिस्व सर्वनाम स्थाने इति सूत्रेण पद संज्ञा विद्यते, तादृश पदात् परस्य आदेः सकारस्य स्थाने सत्वस्य निषेधः न भवति। इति चेत्मैवं स्वादिषु इति या पद संज्ञा ताम आश्रित्य उक्त निषेधो न प्रवर्तते इति सातिग्रहणेन ज्ञापितत्वात्। अवगतम्? केचित् वदन्ति यत् सातिग्रहणेन इदं न ज्ञाप्यते, अपितु अपरं ज्ञापनं क्रियते। किं ज्ञापनं क्रियते? प्रत्यय विषये नायं निषेधः इति ज्ञाप्यते। पंचमी सात् पदाद्यो इत्यत्र पंचमी तत्पुरुषः भाष्यकारेण स्वीकृतः। तस्मिन् पक्षे यः सत्वस्य निषेधः भवति, सः निषेधः प्रत्यय विषये न प्रवर्तते, प्रत्यय विषये इति ज्ञाप्यते। तर्हि दधि सेचौ इत्यत्र सेच इति तु प्रत्ययः नास्ति, अतः तत्र निषेधः भविष्यति। अग्निसात् इत्यत्र तु प्रत्ययः अस्ति सात्, अतः तत्र निषेधः न भविष्यति, किन्तु अग्निसात् इत्यत्रापि निषेधः इष्टः अस्ति, तदर्थं तस्मिन् सूत्रे सातिग्रहणं कृतम्। एवं च रामेषु इत्यत्रापि निषेधः न भवति, कुतः? अत्रापि सु प्रत्ययः अस्ति। अतः अन्यैः उक्तं यत् सात् पदाद्योः इत्यस्मिन् सूत्रे सातिग्रहणं ज्ञापयति यत् प्रत्ययस्य सकारस्य स्थाने यत्र षत्वं प्राप्तं तत्र पंचमी तत्पुरुष पक्षे यः अर्थः स्वीकृतः तेन निषेधः न भवति। अर्थात् प्रत्ययस्य सकारस्य स्थाने यदि सत्वं प्राप्तम् अस्ति चेत् पंचमी समासेन यदि निषेधः प्राप्तः तर्हि न भवति। अर्थात् प्रत्ययस्य सकारस्य स्थाने सत्वं भवत्येव। ततश्च रामेषु इत्यत्र भविष्यति, अग्निसात् इत्यत्र च न भविष्यति। कुतः? सात् पदाद्यो इत्यस्मिन् सूत्रे सातिग्रहणम् अस्ति। किन्तु इदं न सम्यक्, प्रत्यय विषये नायं निषेधः इति ज्ञाप्यते इति तन्न तत्तु उचितं। कुतः? व्यतिशे इत्यादौ षत्वापत्ते, व्यतिशे इत्यादौ षत्वापत्ते। अत्र कर्तरि कर्म व्यतिहारे इति सूत्रमस्ति न वा? कर्तरि
तत्र व्यतिलुनीते कर्म व्यतिहारे आत्मनेपदं विधीयते। अस् धातुः अस्ति, परस्मैपदी अस्ति, अस्ति स्तः सन्ति असि स्तः स्था अस्मि स्वः अस्मि। किन्तु व्यतिपूर्वकः यदा अस् धातुः भवति तदानीं तत्र कर्म व्यतिहारः गम्यमानः भवति, तेन आत्मनेपदं भवति। किं भवति? ततश्च मध्यम पुरुषस्य व्यतिसे इदम् उत्तम पुरुषे भविष्यति। उत्तम पुरुषे मध्यम पुरुषे एक वचने भविष्यति। कथम? व्यति अस् थास्। अधुना थासः से, थासः से इति जातम्। व्यति अस् से, ततः परं तासस्त्योर्लोपः, तासस्त्योर् इत्यनेन अकारस्य अकारस्य सकारस्य लोपः। अकारः क्व गतः? सनसोरल्लोपः। सनसोरल्लोपः इत्यनेन अकारस्य लोपः, तासस्त्योर्लोपः इत्यनेन। तर्हि से इति किम् अस्ति? प्रत्ययः अस्ति। व्यतिसे इत्यत्र प्रकृतेः लोपः सञ्जातः। सनसो रल्लोपः, सनसो असस्तु। अनेन अकारस्य लोपः, तासस्त्योर्लोपः इत्यनेन सकारस्य लोपः। तर्हि से मध्यम पुरुषस्य एकवचनम् अस्ति। एवं च व्यतिसे। अधुना पश्यन्तु, व्यति इत्यत्र इकारः अस्ति, सः इण् अस्ति न? तस्मात् परः प्रत्ययस्य अवयवः सकारः अस्ति, अपदान्तः अस्ति। एवं च आदेश प्रत्ययोः इत्यनेन सत्वं प्राप्तम्। अधुना सात्पदाद्योः इत्यनेन निषेधः कर्तव्यः अस्ति। किं निषेधः कर्तव्यः अस्ति? अत्र षष्ठी तत्पुरुषे तु निषेधः न संभवति। कुतः? पदस्य आदिः सकारः नास्ति। से इति तु पदं नास्ति। पंचमी तत्पुरुषे निषेधः भवति। व्यति अति इति पदम् अस्ति। तर्हि पदात् परः यः आदिः सकारः, तर्हि पदं किम् अस्ति? अति। अति इति पदम् अस्ति न वा? अव्ययम् अस्ति। पुनः एतानि अव्ययानि सन्ति, विभक्ति आगच्छति, तस्याः लुक् भवति। तर्हि पदं किम् अस्ति? अति। तस्मात् परः आदिः सकारः अस्ति न वा? तस्य स्थाने षत्वस्य निषेधः भवति। एवं च व्यतिसे इत्यत्र आदेश प्रत्ययोः इत्यनेन यत् षत्वं प्राप्तं तस्य निषेधः केन सूत्रेण क्रियते? सात्पदाद्योः इति सूत्रेण। स च निषेधः पदस्य आदिः पदादिः इत्यर्थेन न संभवति, अपितु पदात् आदिः पदादिः इत्यर्थेन भविष्यति। यदि वयं सातिग्रहणेन ज्ञापयामः यत् प्रत्यय विषये, प्रत्यय पंचमी समासेन यः मूर्धन्यादेशस्य निषेधः भवति सः न प्रवर्तते, तर्हि व्यतिसे इत्यत्र से तु प्रत्ययः एव अस्ति न वा? तर्हि निषेधः न स्यात्। निषेधः न स्यात् तर्हि अत्र मूर्धन्यादेशस्य प्रसक्तिः भविष्यति न वा?
किन्तु अत्र मूर्धन्याष्टा, अतः सातिग्रहणेन अस्माभिः इदमेव ज्ञापनीयं यत् स्वादिस्व सर्वनाम स्थाने इत्यनेन यस्य पदसंज्ञा भवति तादृशात् पदात् परः यदि आदिः सकारः अस्ति तत्र निषेधः न भविष्यति। सुप्तिगन्तं पदम् इत्यनेन यस्य पदसंज्ञा अस्ति तस्मात् पदात् परस्य आदेः सकारस्य सत्वस्य निषेधः भविष्यति। एवं च व्यतिशे इत्यत्र अति इत्यस्य पदसंज्ञा केन अस्ति? सुप्तिगन्तं पदम् इत्यनेन अस्ति, स्वादिष्व सर्वनाम स्थाने इत्यनेन नास्ति। सुप्तिगन्तं पदम् इत्यनेन तु व्यतिशे इत्यस्य पदसंज्ञा अस्ति। तिगन्तं किम् अस्ति? यदि पृथक् क्रियते चेत् अस् सहितं यद् आसीत् तस्य पदसंज्ञा भवति। तस्मात् अति इत्यस्य पदसंज्ञा स्वादिष्व सर्वनाम स्थाने इत्यनेन नास्ति। अतः यदा वयं सातिग्रहणेन इदं ज्ञापयामः यत् यस्य स्वादिस्व सर्वनाम स्थाने इत्यनेन पदसंज्ञा भवति तस्मात् पदात् परस्य आदेः सकारस्य स्थाने षत्वस्य निषेधः न भवति। सुप्तिगन्तं पदम् इत्यनेन यस्य पदसंज्ञा भवति तस्मात् पदात् परस्य आदेः सकारस्य स्थाने षत्वस्य निषेधः भवत्येव। तदा तु व्यतिशे इत्यत्र षत्वस्य निषेधः सिद्ध्यति। कुतः? अति इत्यस्य सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा अस्ति, स्वादिष्व सर्वनाम स्थाने इत्यनेन पदसंज्ञा नास्ति। यदि प्रत्यय विषये अर्थात प्रत्ययस्य सकारस्य स्थाने अथवा आदेश प्रत्यययोः इत्यनेन यत्र प्रत्ययस्य सकारस्य स्थाने मूर्धन्यादेशः प्राप्तः तत्र पंचमी तत्पुरुषेण निषेधः न भवति इति यदि ज्ञापयामः तदानीं तु व्यतिशे इत्यत्र षत्वस्य निषेधः न स्यात्। यतो यत्र प्रत्ययस्य सकारस्य स्थाने एव मूर्धन्यादेशः प्राप्तः अस्ति न वा? तस्मात् इदं ज्ञापनं उचितम्। न तथा न वक्तव्यं, यतो हि तत्र तु धातोः एव वस्तुतः सुप् आगच्छति। तस्मात् व्यतिशे इदं पदं नास्ति। यथा अनुभवति इत्यत्र अनुभवति इति पदं नास्ति। अनु इदं पृथक् पदमस्ति, भवति इत्येव पदमस्ति। अनुभू इत्यस्मात् लट् लकारः नागतः, धातोः अधिकारः अस्ति। तस्मात् अनु इति पृथक् पदं, भवति इति पृथक् पदम्। अस् धातुः अस्ति, अस् तस्मात् थास् तस्य स्थाने से भवति। अतः अत्र अस् से इदम् इत्यस्य सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा अस्ति। बि अति अस् से इत्यस्य पदसंज्ञा, किन्तु व्यति इत्यत्र बि अपि पदम् अस्ति, अति अपि पदम् अस्ति। यदि समासः स्वीक्रियते चेत् व्यति इदमपि पदम्। अधुना पदादित्वात् सिद्धं, तदेव अग्रे वदति। तदेव अग्रे यत्बाहुः प्रत्यय विषये नायं निषेधः इति ज्ञाप्यते तन्न व्यतिशे इत्यादौ षत्वापत्तेः। किमस्ति? व्यतिशे इत्यत्र षत्वस्य आपत्तिः कथं भविष्यति? आदेशः आदेशस्य सकारः अस्ति इति आश्रित्य वा, प्रत्ययावयवः सकारः अस्ति इति आश्रित्य वा? प्रत्ययावयवः सकारः इत्याश्रित्य प्राप्तिः अस्ति न? तस्मात् आदेश प्रत्यययोः इत्यनेन प्रत्ययावयवस्य सकारस्य स्थाने यत्र मूर्धन्यः शकारः विधीयते तत्र
पंचमी तत्पुरुष पक्षे यह निषेधः स न प्रवर्तते इति यदि ज्ञापयामः तर्हि रामेषु इत्यत्र निषेधः न स्यात्। तत्र मूर्धन्यः सकारः अस्ति इष्टं सिद्धम्। अग्निसात् इत्यत्रापि निषेधः न स्यात्, अतः तत्र निषेधाय सात्विक ग्रहणं चरितार्थं भवति। व्यतिशे इत्यत्रापि निषेधः न स्यात्। तर्हि अत्र मूर्धन्यस्य आपत्तिः अस्ति, अत्र अन्येन उपायेन निषेधः कर्तुं न शक्यते। तस्मात् प्रत्ययविषये अयं निषेधः न प्रवर्तते इति न ज्ञापनीयम्, अपितु स्वादिष्व सर्वनामस्थाने इत्यनेन यस्य पदसंज्ञा भवति तथा भूतात् पदात् परस्य आदेः सस्य सत्वं न भवति इति एव अस्माभिः ज्ञापनीयम्। अवगतम्? तन्न व्यतिशे इत्यादौ सत्त्वापत्तेः। ननु पदस्य आदिः इति पक्षे व्यतिशे इत्यत्र सत्त्वं दुर्वारम्। पदस्य पंचमी तत्पुरुष पक्षे तो निषेधः भविष्यति, किंतु यदि पंचमी तत्पुरुषः न स्यात्, षष्ठी तत्पुरुषः एव स्वीक्रियते, तदा तु अत्र निषेधः न भविष्यति। कुतः? आदौ मनसि शंका अस्ति, से इति पदं नास्ति। से इति पदं कुतः? से इत्यस्य कथं पदसंज्ञा? सुप्तिगन्तं पदम् इत्यनेन प्रकृति प्रत्यय समुदायस्य पदसंज्ञा क्रियते। सुप्तिगन्तम् इत्यनेन अत्र तु प्रकृतिभागः नास्ति, प्रत्ययमात्रस्य तु पदसंज्ञा सुप्तिगन्तं पदम् इत्यनेन न क्रियते। ततश्च व्यतिशे इत्यत्र से इति पदं नास्ति, से इति पदं नास्ति। ततश्च पदस्य आदिः पदादिः इति यः सिद्धान्तभूतः पक्षः अस्ति, तस्मिन् पक्षे तु अत्र सत्त्वस्य निषेधः न स्यात्। तस्मिन् पक्षे इत्युक्ते पंचमी तत्पुरुषः यः स्वीकृतः अस्ति, तस्यापि अग्रे प्रत्याख्यानं भाष्यकारेण कृतं। तर्हि सात्पदाद्यो इत्यत्र षष्ठी तत्पुरुषः एव अस्ति। दधिसेचौ इत्यादौ प्रकारान्तरेण वारणं कृतम्। अधुना पदस्य आदिः पदादिः इत्येव यदि पक्षः अस्ति चेत् तदा व्यतिशे इत्यत्र कथं निषेधः? तदानीं सत्त्वं प्राप्तमस्ति, से इति पदं नास्ति, ततश्च अधुना सत्त्वस्य निषेधः कथं? तर्हि उत्तरमस्ति, से इति पदं विद्यते। से इति पदं कथम् अस्ति तदग्रे वदिष्यामि। ननु पदस्य आदिः पदादिः इति पक्षे व्यतिशे इत्यत्र सत्त्वं दुर्वारम्। सात्पदाद्योः इत्यत्र एवं चिन्तयन्तु, पंचमी तत्पुरुषः अपि अस्ति, षष्ठी तत्पुरुषः अपि अस्ति। पंचमी तत्पुरुष पक्षे तु निषेधः सिद्ध्यति। कुतः? पदात् परः यः आदिः सकारः तस्य स्थाने मूर्धन्यादेशः न भवति। व्यतिशे इत्यत्र अति इति पदम् अस्ति न वा? तस्मात् परः आदिः सकारः अस्ति न वा? तस्य स्थाने सत्त्वस्य निषेधः भविष्यति। षष्ठी तत्पुरुष पक्षे तु निषेधः भवितुं कुतः? तर्हि प्रश्नकर्तुः मनसि इयं शंका अस्ति यत् व्यतिशे इत्यत्र से इति पदं नास्ति। कुतः? प्रत्ययमात्रम् अस्ति, प्रत्ययमात्रस्य तु पदसंज्ञा न भवति। ततश्च पदस्य आदिः यत्र दन्त्यः सकारः नास्ति, पदस्य, तर्हि कथं निषेधः? तर्हि तथा न वक्तव्यम्। सामान्येन उत्तरं उत्तरम् अस्ति यत् व्यपदेशिमद्भावः भवति न वा? प्रकृति प्रत्यय इत्यस्य स्थाने अधुना प्रत्ययः एव अवशिष्टः अस्ति व्यपदेशभावेन, स एव समुदायः अस्ति। तस्मात् तस्य सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा अस्ति। अतः तत्पदम् अस्ति, तस्मात् से इति पदं, तस्य आदिः सकारः अस्ति, तस्य सत्त्वस्य निषेधः
किं वक्तव्यं? से इदमपि पदमस्ति। से कुतः? व्यपदेशिवद् भावेन। यथा आभ्याम इत्यादौ आ इत्येव अवशिष्यते तदानीं तदपि अङ्गं भवति न वा? अतएव सुपिचा इत्यनेन दीर्घः भवति। अतः अस् से इति आसीत्, अधुना प्रकृतिभागस्य लोपः सञ्जातः अस्ति, तथापि प्रत्ययस्य पदत्वं भवत्येव। किन्तु तत्र व्यपदेशिवद् भावेन पूर्वपक्षे पदत्वं न स्वीकरोति, अतः तेन अत्र प्रश्नः क्रियते। न च व्यपदेशिवद् भावेन से इत्यस्यापि तिङन्तत्वात् पदत्वं शङ्क्यम्। व्यपदेशिवद् भावेन से इति पदमस्ति, तर्हि इति शङ्का न कर्तव्या। व्यपदेशिवद् भावेन से इति पदं भवितुं नार्हति। कुतः? प्रत्ययग्रहणे यस्मात् सः विहितः तदादेरेव ग्रहणात्। प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य पदसंज्ञा भवति। सुप्तिगन्तं पदम् अत्र सुबन्तं तिङन्तं च। सुबन्तम् इत्यस्य कः अर्थः? सुबन्त तदादि। तिङन्तम् इत्यस्य कः अर्थः? तर्हि अत्र से अत्र तदादि नास्त्येव। तदादि, तर्हि से इदं तिङन्त तदादि नास्ति। अतः अत्र व्यपदेशिवद् भावेन तिङन्तत्वं वक्तुं शक्यते, तदादित्वं वक्तुं कुतः? तदादि लुप्ता एव अस्ति। तस्मात् से इत्यस्य पदत्वं नास्ति। अतः पदस्य आदिः पदादिः इत्यस्मिन् पक्षे व्यतिशे इत्यत्र मूर्धन्यस्य शकारस्य निषेधः न स्यात्। अतः षष्ठी तत्पुरुष पक्षे अयं दोषः विद्यते। यदि व्यतिशे इत्यत्र व्यपदेशिवद् भावेन पदत्वं स्वीकुर्मः, तर्हि रामेषु इत्यत्रापि सु इत्यस्य व्यपदेशिवद् भावेन तत्र सुबन्त तदादित्वं स्यात्, तर्हि सु इत्यस्यापि पदत्वं स्यात्। एवं च अत्रापि पदस्य आदिः दन्त्यः सकारः अस्ति, तत्रापि मूर्धन्यस्य निषेधः स्यात्। किन्तु रामेषु इत्यत्र मूर्धन्य सकारः इष्टः अस्ति। अतः व्यपदेशिवद् भावेन व्यतिशे इत्यत्र से इत्यस्य पदत्वं वक्तुं न शक्यते। प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः एव ग्रहणात्, अन्यथा रामेषु इत्यादौ अपि सत्तु निषेधापत्तिः इति चेत् सत्यम्। प्रश्नः अस्ति, व्यतिशे इत्यत्र पदस्य आदिः पदादिः इत्यस्मिन् पक्षे मूर्धन्यस्य शकारस्य निषेधः न स्यात्, कुतः? से इति पदं नास्ति इति प्रश्नकर्तुः अभिप्रायः। अधुना उत्तरं ददातु। यत् से इति पदमस्ति, कथं पदमस्ति? यथा राजपुरुषः इति समस्तं पदमस्ति, राजन् गस् पुरुष सु इति अवस्थायाम् अस्य समाससंज्ञा भवति न वा? ततः परं तस्य प्रातिपदिक संज्ञा भवति न वा? ततः परं सुबो धातु प्रातिपदिकयोः इत्यनेन शुभलुक् भवति। अधुना राजपुरुष इति अवशिष्टम्, अस्य पुनः प्रातिपदिक संज्ञा क्रियते वा? न क्रियते, अपितु एकदेश विकृतम् अनन्यवत् इति न्यायेन राजन् गस् पुरुषु इत्यत्र या प्रातिपदिक संज्ञा आसीत् सा एव राजपुरुष इत्यत्र अस्ति इति अङ्गीक्रियते। एकदेश विकृतम् अन्यवत् न भवति। राजन् गस् पुरुषसु इति यदि प्रातिपदिकम् अस्ति चेत् राजपुरुष इदमपि प्रातिपदिकम् अस्ति।
तथैव व्यति अस से अस्याम अवस्थायाम अस से इदं तिगंत तदादि अस्ति न वा? अतः अस्य पद संज्ञा अस्ति। अधुना एक देशः विकृतः अस्ति, अतः एक देश विकृत न्यायेन से इत्यस्य पद संज्ञा विद्यते, तस्मात् से इति पदम अस्ति। एवं च पदम अस्ति से, तस्य आदि सकारः अस्ति, तस्य स्थाने आदेश प्रत्ययोः इत्यनेन सत्वं प्राप्तं, तस्य सात् पदाद्योः इत्यनेन निषेधः भवति। एवं च पंचमी तत्पुरुषो वा स्यात्, षष्ठी तत्पुरुषो वा स्यात्, व्यति से इत्यत्र उभयथापि निषेधः सिद्धः। अवगतम्? कश्चित् प्रश्नः? इति चेत् सत्यं न वयं प्रत्ययमात्रस्य तदन्ततां ब्रूमः। से इत्यत्र व्यति से इत्यत्र से इति अस्ति, तदेव तिगंत तदादि अस्ति इति अस्माभिः नोच्यते। अपितु किंतु प्रकृति प्रत्यय समुदाये प्रवृत्तां पद संज्ञाम् अस से इत्यस्याम् अवस्थायां तु प्रकृति प्रत्यय समुदायः अस्ति न वा? अस से अस इति प्रकृति अस्ति, से इति प्रत्ययः अस्ति, तस्मात् अस से इदं तिगंत तदादि अस्ति न वा? अतः अस से इत्यत्र प्रकृति प्रत्यय समुदाये प्रवृत्ता या पद संज्ञा, सा एव पद संज्ञा प्रकृति भागस्य लोपानन्तरम् एकदेश विकृतम् अनन्यवत् इति न्यायेन से इत्यत्र आगच्छति। ततश्च से इति पदम् अस्ति, तस्य आदिः सकारः अस्ति, अतः सात् पदाद्यो इत्यत्र पदात् आदिः पदादिः इति समासः भवेत्, पदस्य आदिः पदादिः इति समासः वा भवेत्, उभयथापि षत्वस्य निषेधः सिद्धिः। अवगतम्? न वयं प्रत्ययमात्रस्य तदन्ततां ब्रूमः, किन्तु प्रकृति प्रत्यय समुदाये प्रवृत्तां पद संज्ञाम् एकदेश विकृत न्यायेन लुप्त प्रकृति के प्रत्ययेपि आनयामः। इदं च अस्माभिः अवश्यं स्वीकर्तव्यम्। कुतः? यथा रामौ रामः इत्यादौ अपि अस्माभिः इदं स्वीकर्तव्यम्। पश्यन्तु, राम औ इति अस्ति, राम औ। रामौ इत्यत्र यदि कश्चित् पृच्छति रामौ इति सुबन्त तदादि अस्ति वा? कुतः? अयं यः औ सम्प्रति दृश्यते सः सुप् नास्ति। राम औ अत्र वृद्धिरेचि इत्यनेन सूत्रेण वृद्धिरूपः एकादेशः सञ्जातः अस्ति। तस्मात् अयं तु आदेशः औकारः अस्ति, राम औ। अत्र अवर्णात् एचि परे पूर्वपरयोः स्थाने वृद्धिरूपः एकादेशः भवति। तस्मात् प्रकृतेः अकारस्य प्रत्ययस्य औकारस्य स्थाने अयम् औकारः सञ्जातः अस्ति न वा? तस्मात् रामौ इत्यत्र यः औकारः दृश्यते सः सुप् नास्ति। तत्र स्थानिवत् भावेन अपि सुप् न भविष्यति, यतोहि केवलं सुपः स्थाने सः आदेशः न सञ्जातः। प्रकृतेः भागस्य स्थाने अपि सञ्जातः अस्ति, प्रत्ययस्यापि स्थाने सञ्जातः अस्ति। अतः अयं सुप्। तर्हि रामौ इत्यस्य कथं पदत्वम्? रामः इत्यत्र पदत्वं वक्तुं शक्यते, क्लेशः नास्ति। विसर्गः सुप् अस्ति, तस्मात् रामः इदं सुबन्त तदादि अस्ति, अतः पदम् अस्ति। पुनः रामाभ्याम् इत्यत्र वक्तुं शक्यते, किन्तु रामौ रामाः इत्यत्र वक्तुं, किन्तु रामौ इति पदम् अस्ति इति अस्माभिः उच्यते।
कथं पदमस्ति तर्हि इदमेव अस्माभिः वक्तव्यं राम औ अस्याम् अवस्थायां राम इति प्रकृतिभागः अस्ति औ इति सुप्रत्ययः अस्ति तस्मात् राम औ इति समुदायः सुबन्त तदादि अस्ति अतः राम औ इत्यस्य सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा भवति अधुना तत्र संध्या विकारः संजातः अस्ति तस्मात् राम औ इत्यस्याम् अवस्थायां या पदसंज्ञा संजाता सा एव पदसंज्ञा एकदेश विकृतम् अनन्यवत् इति न्यायेन रामौ इत्यत्र आगच्छति तद्वत् व्यतिशे इत्यत्रापि व्यति अस से इति अवस्थायाम् अस से इति समुदायस्य तिगन्त तदादित्वम् अस्ति अतः तस्याम् अवस्थायां सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा भवति ततः परं प्रकृतिभागस्य लोपानन्तरम् अवशिष्टे से इत्यत्रापि एकदेश विकृतम् अनन्यवत् इत्यनेन पदसंज्ञा विद्यते पुनः पदसंज्ञा कर्तव्या प्रकृते लोपात् प्राक् या पदसंज्ञा सा एव सम्प्रत्यपि एकदेश विकृतम् अनन्यवत् इति न्यायेन आगच्छति अतः व्यतिशे इत्यत्र से इति पदम् अस्त्येव सम्प्रति भवतां प्रश्नस्य उत्तरं जातम् न वयं प्रत्ययमात्रस्य तदन्ततां ब्रूमः किन्तु प्रकृति प्रत्यय समुदाये प्रवृत्तां पदसंज्ञाम् एकदेश विकृत न्यायेन लुप्त प्रकृति के प्रत्यये अपि आनयामः रामौ रामाः इत्यादौ अपि एकदेश विकृत न्यायेनैव पदत्वम् कथम एकादेशात् प्रागेव पदसंज्ञा प्रवृत्तेः राम औ इत्यस्याम् अवस्थायामेव पदसंज्ञा संजाता आसीत् सा एव पदसंज्ञा एकादेशः या संजाता अस्ति तदनन्तरं तिष्ठति केन एकदेश विकृतम् अनन्यवत् इति न्यायेन अतः पुनः कर्तव्या नास्ति यदि पुनः कर्तव्या स्यात् तदा तु क्लेशः स्यात् यतोहि अधुना तु सुप्रत्ययः नास्ति अत्र औ सुप् अस्ति इति ज्ञानं नास्ति अयं तु नूतनः औकारः आगतः अस्ति अत्र स्थानिवद्भावेन औकारे सुप्तो आनेतुं न शक्यते कुतः सुपः स्थाने अयम् आदेशः न जातः अकारस्य औकारस्य च स्थाने अयम् औकारः आगतः अस्ति अवगतम् अनादिवद्भावेन न कर्तुं शक्यते तदपि सः अपि एकः उपायः अस्ति तत्र अपरः मार्गः एवम् अस्ति रामौ इत्यस्य यदि कार्यकालपक्षे कोऽपि पृच्छति अहं तु राम औ इत्यस्याम् अवस्थायां पदसंज्ञां कृतवान् न वा इति कश्चित् विस्मृतवान् अधुना रामौ इति अस्ति अस्य सा पदसंज्ञाम् इच्छति तदा तु पदसंज्ञा न भविष्यति यतोहि अत्र सुप् इत्यस्य ज्ञानं न सम्भवति तदा अस्माभिः वक्तव्यं तदानीं पुनः अपि पदसंज्ञा भवितुम् अर्हति कथं तर्हि अन्तादिवच्च इति सूत्रमस्ति न वा कः अर्थः यो अयम् एकादेशः कस्मिंश्चित् उदाहरणे समन्वयं दर्शयति शिवेहि शिव एहि शिव आ इहि गुणः शिव एहि कथं समन्वयः अन्तादिवच्च इति भवती वक्तुं प्रभवति अन्तादिवच्च इति सूत्रस्य यः अर्थः सम्प्रति भवद्भिः उक्तः स एव अर्थः ज्ञायते अथवा अन्यः अपि अर्थः ज्ञायते
यो अयम एकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत्। कः अभिप्रायः? पूर्वस्य अन्तवत् भवति, अर्थात् एहि इत्यत्र एकादेशः एकारः अस्ति, सः पूर्वस्य अन्तवत्। पूर्वं किम् आसीत्? आ, तस्य अन्तवत् भवति, अर्थात् तस्य अन्ते किम् आसीत्? तस्मात् एवं वक्तव्यम्। अस्माभिः अन्तादिवच्च इति सूत्रस्य कः अर्थः वक्तव्यः? यो अयम् एकादेशः, तस्य यः पूर्वः स्थाने, तद्घटितः यः समुदायः, तत्र ये धर्माः सन्ति ते एकादेशे आगच्छन्ति। एवमेव एकादेशस्य यः परः स्थाने, तद्घटितः यः, तत्र ये धर्माः ते एकादेशे आगच्छन्ति। शिव आ इहि इति आसीत्, अधुना किं जातम्? ए। तर्हि कः एकादेशः सञ्जातः? एकारः। तस्य पूर्वः स्थानी कः? आङ्। तद्घटितः समुदायः व्यपदेशीवद्भावेन स एव। तत्र कः धर्मः अस्ति? तत्र आङ्त्वम् अस्ति, उपसर्गत्वम् अस्ति, तत् एकादेशे आगच्छति, ए इत्यत्र आगच्छति। एवं च एकारः किमस्ति? आङ् अस्ति, तेन ओमाङ्गोश्च इत्यनेन पररूपं सिद्ध्यति। तथैव रामौ इत्यत्र एकादेशः सञ्जातः अस्ति न वा? रामौ इत्यत्र राम औ इति आसीत्, आ औ इत्यनयोः स्थाने वृद्धिरेचि इत्यनेन एकादेशः सञ्जातः। तर्हि एकादेशस्य परः स्थाने कः अस्ति? तत्र कः धर्म? तद्घटितः समुदायः स एव। तत्र कः धर्मः? सुप्तधर्मः। सः एकादेशे औ इत्यत्र आगच्छति। तस्मात् औ इति किमस्ति? सुप्। अधुना मान्तं यदस्ति राम, तत् एकदेश विकृतं न्यायेन तदादि अस्ति। प्रकृति यद्यपि अदन्तः आसीत्, अधुना एकदेश विकृतम् अनन्यवत् इति न्यायेन मान्तभागः यः अस्ति सः प्रकृतिभागः अस्ति। एकादेशः यः औ अस्ति सः अधुना अन्तादिवच्च इत्यनेन सुप् अस्ति। एवं च राम औ अयं भागः अपि सुबन्त तदादि अस्ति। तस्मात् अनया रीत्या अपि तत्र पदत्वं वक्तुं शक्यते। अवगतम्? किन्तु इदं तत् मनसि अनङ्गीकृत्य अत्र प्रतिपादयति। किन्तु अयमपि सिद्धान्तः अस्त्येव। अयं ग्रन्थकारः यः लिखति तं पक्षं परित्यज्य लिखति। अत्र शब्दरत्ने इदं सर्वमपि वदिष्यति। भवतां मनसि केचन प्रश्नाः सन्ति, तेषां विषये शब्दरत्ने अवश्यं वदिष्यति। रामौ रामाः इत्यादौ अपि एकदेश विकृतन्यायेन पदत्वम् एकादेशात् प्रागेव पदसंज्ञा प्रवृत्ते, न तु एकादेशे कृते सुप्तिगन्तम् इत्यस्य प्राप्तिः अस्ति। सुप्तिगन्तं पदम् इत्यनेन प्राप्तिः नास्ति। कुतः? रामौ इत्यत्र औ इति सुप् नास्ति। अस्ति चेत् अन्तादिवच्च इत्यनेन कर्तव्यम्, अन्यथा तु नास्ति। उभयतः आश्रयणे नान्तादिवत् इति सिद्धान्तात्। अधुना सः वदति यत् उभयताश्रयणे अन्तादिवत् न भवति। अधुना रामौ इत्यत्र औ इत्यत्र परादिवत् भावेन सुप्तम् अङ्गीक्रियते चेत् राम इति मान्ते प्रकृतित्वं नास्ति। यदि पूर्वान्तवत् भावेन रामौ इत्यत्र प्रकृतित्वं
पूर्वान्तवत् भावेन रामौ इत्यत्र प्रकृतित्वम् आगमिष्यति न वा? यतोहि एकादेशस्य पूर्वः स्थानिकः अस्ति। तद्घटितः समुदायः राम, तत्र प्रकृतित्वम् अस्ति, प्रातिपदिकत्वम् अस्ति, तदादित्वम् अस्ति। तद् एकादेश विशिष्टे यदि आनयामः तर्हि रामौ इत्यत्र प्रकृतित्वमेव अधुना अस्ति। औकारे औकार पर्यन्तं प्रकृतित्वम् आगतम्, अधुना सुप् नास्ति। यदि औ इत्यत्र सुप्तम् आनीयते चेत् मान्ते प्रकृतित्वं नास्ति, यतोहि प्रकृतित्वं तु अदन्ते आसीत्। उभयं स्वीकुर्मः तर्हि उभयं स्वीकर्तुं न शक्यते। तस्मात् एकादेशात् प्राक् या पदसंज्ञा कृता राम औ इति अवस्थायां या पदसंज्ञा कृता सा एव एकदेश विकृतम् अनन्यवत् इति न्यायेन रामौ इत्यत्र आगच्छति। किन्तु अयम् एकः पक्षः अस्ति, अपरः अपि पक्षः अस्ति यत् रामौ इत्यत्र परादिवद्भावेन औ इत्यत्र सुप्त्वं संसाध्य मान्ते राम इति मान्ते एकदेश विकृतम् अनन्यवत् इति न्यायेन प्रकृतित्वं स्वीकृत्य राम इति प्रकृतिः अस्ति, औ इति सुप् अस्ति। तस्मात् राम औ इति सुबन्त तदादिः अस्ति। अतः पुनरपि सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा वक्तुं शक्यते। अतः उभयथापि अस्ति। अर्धाधिक विकारः कहा जाता है? राम इत्यत्र कति मात्राः? रा आ म आ, एकस्याः एव मात्रायाः विकारः संजातः अस्ति। अर्धात् अपि न्यूनः विकारः अस्ति। अकार मात्रस्य एव विकारः संजातः न वा? राम इति मान्तं तु अस्त्येव, अकारः एकादेशेन अपहृतः अस्ति। अतः अत्र अर्धाधिक विकारः नास्ति, अर्धविकारः अपि नास्ति। तत्र अस्ति। तस्मात् तत्र किं जातम् अस्ति? तत्रापि अर्धाधिक विकारः नास्ति। इत्युक्ते कुतः? अर्धविकारः अस्ति। अस् इत्यत्र कति मात्राः? एका मात्रा। सकार तर्हि से इत्यत्र तु सार्धद्विमात्रा अस्ति। अतः तत्रापि अर्धविकारः नास्ति। कुर्वन्तु नाम अस् इत्यत्र सार्धैकमात्रा, से इत्यत्र अधुना अस् से इति समुदाये कति मात्राः? एकारस्य मात्रा द्वयम्, अकारस्य एका मात्रा, द्वयोः सकारयोः तर्हि चतस्रः मात्राः सन्ति। तयोः मध्ये सार्धैकमात्रा लुप्ता अस्ति। अतः अर्धात् अपि न्यूनः एव विकारः अस्ति। एवं च व्यतिसे इत्यत्र से इत्यत्र पदत्वम् अस्ति। कथमस्ति? एकदेश विकृतम् अनन्यवत् इति न्यायेन अस्ति। अत्र पूर्वान्तवद् भावः परादिवद् भावः कर्तुं न शक्यते, तत्र एकादेशः नास्ति। अतः व्यतिसे इत्यत्र तु एकदेश विकृतम् अनन्यवत् इति न्यायेनैव पदत्वं स्वीकर्तव्यम्। रामौ इत्यत्र तु उभयथापि वक्तुं शक्यते। एकदेश विकृतम् अनन्यवत् इति न्यायेन, अथवा रामौ इत्यत्र औकारे परादिवद् भावेन सुप्त्वं मान्ते च एकदेश विकृतम् अनन्यवत् इत्यनेन प्रकृतित्वं संसाध्य पुनरपि सुप्तिगन्तं पदम् इत्यनेन पदत्वं स्वीकर्तुं शक्यते। अवगतं? तर्हि इतोपि अग्रे गच्छामः अथवा? अस्तु, अवगतं? केन नावगतं? येन नावगतं तेन प्रष्टुं शक्यते, अन्यथा इदं समापयामः मूलम्। इतोपि एका पंक्तिः। यत्तु वदन्ति
प्रकृति सन्निधाने प्रत्ययस्य पदत्वं नास्ति। प्रकृति सन्निधाने प्रत्ययस्य पदत्वं तत्र रामेषु इत्यत्र यदि व्यपदेशिवद्भावेन सु इत्यत्र सुबन्तत्वं स्यात् तर्हि तस्य पदत्वं स्यात्। तेन पदस्य आदिः पदादिः इत्यस्मिन् पक्षे मूर्धन्यस्य सकारस्य निषेधः स्यात्। अतः केचन वदन्ति यत् प्रकृतिसन्निधाने प्रत्ययस्य पदत्वं नास्ति। प्रकृतिसन्निधाने प्रत्ययस्य पदत्वं न भवति। प्रकृति यदि लुप्ता तदा तु केवलस्य प्रत्ययस्यापि पदत्वं भवितुमर्हति। यथा व्यतिशे इत्यत्र प्रकृति लुप्ता अस्ति, प्रत्ययमात्रम् अवशिष्टम् अस्ति, अतः तस्य पदत्वं स्वीकर्तुं, किन्तु रामेषु इत्यत्र तु प्रकृतिः अस्ति, अतः तत्र सु इत्यस्य पदत्वं स्वीकर्तुं न शक्यते। अतः व्यतिशे इत्यत्र सत्वस्य निषेधः भविष्यति, रामेषु इत्यत्र सत्वस्य निषेधः न भविष्यति। किन्तु इदं कथनं नोचितं। किमर्थम् इदम् उच्यते? प्रकृति सन्निधाने प्रत्ययस्य पदत्वं व्यपदेशिवद्भावेन नैव भविष्यति। व्यपदेशिवद्भावः कदा भवति? यदा असहाय प्रकृति अपि अस्ति, प्रत्ययः अपि अस्ति, तर्हि तत्र तु तदन्त तदादि अस्ति। अतः केवलं प्रत्यये तदन्त तदादित्वं किमर्थं स्वीकर्तव्यं? तत्र व्यपदेशवद्भावः न भविष्यति। असहाय व्यपदेशवद्भावः भवति, ससहाय व्यपदेशवद्भावः न भवति। अतः प्रकृति सन्निधाने तु प्रत्ययस्य पदत्वं प्राप्तमेव नास्ति, तत् कथनस्य आवश्यकता नास्त्येव। प्रकृति सन्निधाने प्रत्ययस्य पदत्वं नास्ति। कुतः? तर्हि ते वदन्ति मंत्रेषु सर्वेषाम् इत्यादि निर्देशात्। यदि प्रकृति सन्निधाने अपि प्रत्यय मात्रस्य पदत्वं स्यात् तर्हि मंत्रेषु इत्यत्र मूर्धन्यः सकारः न स्यात्। सर्वेषाम् इत्यत्र मूर्धन्यः सकारः न स्यात्, किन्तु दृश्यते। अतः वयम् इदं कल्पयामः यत् प्रकृति सन्निधाने प्रत्यय मात्रस्य पदत्वं न भवति। तदिति तन्मन्दम्। तन् कुतः? उक्तरीत्या पदत्वाभावे न्याय सिद्धे ज्ञापनस्य असंभवात् अनुपयोगात्। उक्तरीत्या इत्युक्ते प्रत्यय ग्रहणे यस्मात् सह विहितः तदादेः तदन्तस्य ग्रहणं भवति। अतः यत्र तदादि तदन्तम् अस्ति तत्र तदादि तदन्तस्यैव पदसंज्ञा भवति। कस्य पदसंज्ञा जाता? अस् से इत्यस्यैव पदसंज्ञा जाता। से इत्यस्य पदसंज्ञा कृता वा? यदा असः लोपः संजातः तदा एकदेश विकृतम् अनन्यवत् इति न्यायेन से इत्यत्र सा पदसंज्ञा भवति। तथैव मन्त्रेषु, अत्र मन्त्रेषु इत्यस्यैव पदसंज्ञा भवति। सु इत्यस्य तु पदसंज्ञा न भवति। सु इत्यस्य पदसंज्ञा प्राप्ता एव नास्ति। कथम् उच्यते प्रकृति सन्निधाने प्रत्ययस्य पदत्वं न? प्रकृति सन्निधाने प्रत्ययस्य पदत्वं केन प्राप्तम्? तदेव वदति उक्तरीत्या पदत्वाभावे न्याय सिद्धे। न्यायतः एव प्रकृति सन्निधाने प्रत्यय मात्रस्य पदत्वाभावः प्राप्तः अस्ति। प्रकृति सन्निधाने प्रत्यय मात्रस्य पदत्वं केन प्राप्तम्? तत्र सुबन्त तदादित्वं नास्ति। सुप्तिगन्तं पदम् इत्यनेन प्रकृति प्रत्यय समुदायस्य पदसंज्ञा भवति, प्रत्यय मात्रस्य पदसंज्ञा न भवति। प्रत्यय मात्रस्य तस्मात् पदसंज्ञा नैव प्राप्ता, तत् कथनस्य का आवश्यकता? यदि भवन्तः वदिष्यन्ति व्यपदेशिवद्भावेन तर्हि व्यपदेशिवद्भावः न भविष्यति। असहाये व्यपदेशवद्भावः भवति, ससहाये न भवति। एवं च अस्माकम् अयं निष्कर्षः अस्ति। इत्युक्ते स्वतः एव तत्र पदत्वाभावः सिद्धः अस्ति। न्यायसिद्धे इत्युक्ते अत्र कोऽपि न्यायः न विवक्षितः। सुप्तिगन्तं पदम् इत्यनेन समुदायस्यैव पदसंज्ञा भवति, प्रत्ययस्य पदसंज्ञा नैव भवति।
पुनः इदं ज्ञापनं केन प्रमाणेन क्रियते, पुनः कृतं तर्हि अस्य किं फलम्? उपयोगः नास्ति, अस्य सिद्धान्तस्य कोऽपि उपयोगः नास्ति। एवं च निष्कर्षः अयमस्ति, आदेशप्रत्यययोः इति सूत्रमस्ति, तस्य अर्थः इणुकुभ्यां परस्य अपदान्तस्य आदेशस्य प्रत्ययावयवस्य च सस्य स्थाने अयम् अर्थः अस्ति। अत्र दधिसेचौ दधिसेचः इत्यत्र प्रश्नः आगच्छति यत् अत्र उभयथापि पक्षः अस्ति, षष्ठी तत्पुरुषः पुनः उपपदसमासः। षष्ठी तत्पुरुषः यदा अङ्गीक्रियते तदा सेच इति पदम् अस्ति, ततश्च सात्पदाद्योः इत्यनेन षत्वस्य निषेधः तत्र सिद्ध्यति। किन्तु उपपदसमासः यदा अङ्गीक्रियते तदा तु सेच इति पदं नास्ति, एवं च सकारः पदादिः नास्ति। तर्हि कथं तत्र षात्पदाद्योः इत्यनेन निषेधः स्यात्? तर्हि तदर्थं भाष्यकृद्भिः सात्पदाद्योः इत्यत्र यत् पदादि इति पदमस्ति तस्य द्विधा व्याख्यानं कृतम्। एकः अर्थः अस्ति पदस्य आदिः पदादिः, अपरः अर्थः अस्ति पदात् आदिः पदादिः। तस्मात् पदात् आदिः पदादिः इत्यस्य अर्थः अस्ति पदात् परः यः आदिः सकारः तस्य स्थाने मूर्धन्यः न भवति। अतः दधिसेचौ इत्यत्र यदि उपपदसमासः तदा पंचमी समासेन निषेधः, यदि षष्ठी तत्पुरुषः तर्हि षष्ठी तत्पुरुषेण निषेधः। तदा प्रश्नः आगतः रामेषु इत्यत्रापि निषेधः स्यात्, कुतः रामे इति पदमस्ति, केन पदसंज्ञा? तर्हि सुप्तिगन्तं स्वादिष्व सर्वनामस्थाने इत्यनेन पदसंज्ञा अस्ति। तदा उक्तं सात्पदाद्योः इत्यत्र सातिग्रहणेन इदं ज्ञाप्यते यत् यस्य स्वादिष्व सर्वनामस्थाने इत्यनेन पदसंज्ञा भवति तथा भूतात् पदात् परस्य आदेः सकारस्य स्थाने सत्वस्य निषेधः न भवति, तेन रामेषु इत्यादौ सिद्ध्यति। तथा परं व्यतिशे इत्यत्र पंचमी तत्पुरुषे तु सत्वस्य निषेधः सिद्ध्यति। षष्ठी तत्पुरुषे कथं स्यात्? से इति पदं नास्ति। तदा उत्तरं देयं से इदमपि पदमस्ति। कुतः? अस् से इत्यस्याम् अवस्थायां या पदसंज्ञा प्रवृत्ता अस्ति सा एव पदसंज्ञा एकदेश विकृतम् अनन्यवत् इति न्यायेन से इत्यत्र विद्यते। तस्मात् से इति पदमस्ति, तस्य आदिः सकारः अस्ति। अतः व्यतिसे इत्यत्र पंचमी तत्पुरुष पक्षे अपि मूर्धन्यः सकारः न भवति, षष्ठी तत्पुरुष पक्षे अपि मूर्धन्यः सकारः न भवति। इदं च अवश्यम् अङ्गीकर्तव्यं। तथा रामौ रामः इत्यादौ अपि एकदेश विकृतम् अनन्यवत् इति न्यायेनैव पदत्वं भवति। कति वादनं यावत् कालः अस्ति? आचार्यान् आह्वयन्तु। हाँ, उच्यताम्। रामो इत्यत्र परादिवद्भावेन सुप्तमानीय पदत्वम् उक्तं, तत्र एकदशविकृतन्यायेन राम इति प्रकृतित्वमपि भवति इति उक्तं। राम इति मान्ते प्रकृति, मान्ते प्रकृति। तर्हि इदानीम् उभयता आश्रयणे नान्तादिवत् इत्यस्य प्रसङ्गः को भवति? प्रसङ्गः सः किं विचिन्त्य ददाति? सः एवम् एकदेश विकृतम् अनन्यवत् इति न्यायस्य आश्रयणम् अकृत्वा किं वक्तुम् इच्छति? रामौ इत्यत्रैव औ इत्यत्र सुप्तमस्ति परादिवद्भावेन, पुनः रामौ इत्यत्रैव पूर्वान्तवद्भावेन प्रकृतित्वं, प्रकृतित्वमपि अन्तादिवच्च इत्यनेनैव आनयति। कथं? पूर्वान्तवद्भावेन। सुप्तमपि औकारे केन न्यायेन आनयति? अन्तादिवच्च इत्यनेनैव। अतः उभयता आश्रयणं सः करोति, तदर्थम् उक्तम् उभयताश्रयणे नान्तादिवत्। किन्तु द्वयोः आश्रयणं क्रियते तदा तु पदत्वं सिद्ध्यते। एकदेश विकृतम् अनन्यवत् इत्यस्य अनाश्रयणं कृत्वा एवं वदति।
परन्तु यत्र क्वापि वा भवतु तत्र उभयताश्रयेण नान्तादिवत् इत्यत्र सर्वत्र एकदशविभक्तन्यायेन कर्तुं शक्यते वा? हाँ सत्यं तथैव कर्तव्यम् उभयोः धर्मयोः आनयनं तेन सूत्रेण न कर्तव्यम् एकस्य अन्येन प्रकारेण तदा भवत्येव तर्हि अत्र उभयताश्रयेण नान्तादिवत् इत्यस्य प्रवृत्तिर् कुत्र भवति? इत्युक्ते सः अत्र अस्य फलं नास्ति सः एवं कर्तुम् एकदेशविकृतम् अनन्यवत् इति न्यायम् अस्वीकृत्य सः अन्तादिवच्च इत्यनेनैव भवितुमर्हति वा तदा तु भवितुम् नार्हति अस्य न्यायस्य फलं किं तदहं श्वः वदिष्यामि अधुना मनसि नास्ति कश्चित् स्मरति वा उभयताश्रयणेनान्तादिवत् इत्यस्य फलम् इत्युक्ते सः न्यायः अवश्यं स्वीकर्तव्यः तस्य फलानि सन्ति